घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नाम शिष्वधितिष्ठे पिता नमस्ते अस्तु माहि गुंसेः निवतयाम्यायुखेन्नात् प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितदुरितानि परासुवा जन्मदरन्तन्न आसुवा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वेखां वा एकवेदानागुंरसो यत्साम सर्वेखामेवैनमे तद्वेदानागुंरसेनाभिषिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शंकर महारुद्रः प्रीयता नमः श्रीशाम्ब सदाशिवार्पणमस्तु। ॐ मनो ज्योतिर्जुषतामाजस्य बृहस्पतिर्जयमिमन्तनो त्वरिष्ठं जयगुं समिमन्तधातु विश्वे देवास इह मादयन्ताम् ॐ प्रतिष्ठा ॐ हृदयाय नमः ॐ अबोधग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्म जह्वा इव प्रभया मुज्जिहानाः प्रभानवः शिश्रते नाकमच्छ शीर्षे स्वाहा